हरि ओं श्री गुरुभ्यो नमः। श्री सीतालक्ष्मण भरत शत्रुघ्नान्वसमेत श्रीरामचंद्र स्वामिने नमः। अथ मंगलश्लोक। एवमेतस्तु वृत्तम् आख्यानं भद्रमस्तु वः प्रव्याहरद विश्रब्दं बलं विष्णो प्रवर्ततां लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषाम् इन्दीवरश्यामो हृदये सुप्रतिष्ठितः काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी देशोऽयं क्षोभरहिता ब्राह्मणा सन्तु निर्भयाः कावेरी वर्धतं काले वर्षतु वासवः श्रीरङ्गनाथो जयतु श्रीरङ्गाशीषवर्धताम् स्वस्ति प्रजाभ्यं परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। मङ्गलं कौसलेन्द्राय महनीयगुणाब्धे चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् वेदवेदान्तवेद्याय मेघश्यामलमूर्ते पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते भाग्यानं परिपाकाय भव्यरूपाय मङ्गलम् पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलम् त्यक्तसाकेतवासाय चित्रकूटविहारिणे शिव्याय सर्वयमिनां धीरोदाराय मङ्गलम् सौमित्रिणा च चाणक्य चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलम् दण्डकारण्यवासाय खण्डितामरशत्रवे गृध्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलम् सादरं शबरीदत्त फलमूलाभिलाषिणे सौलभ्यपरिपूर्णाय सत्तोरिक्ताय मङ्गलम् हनुमः समवेदाय हरीशाभीष्टदायिने वालिप्रमथनायास्तो महाधीराय मङ्गलम् श्रीमते रघुवीराय सेतूलङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम् आसाद्यनगरीं दिव्याम् अभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् आसाद्यनगरीं दिव्याम् अभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् मङ्गलाशासनपरैः मदाचार्यपरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। सर्वं श्रीकृष्णार्पणमस्तु। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे।